प्रवचनाभ्यां न प्रमुदितव्यम् इति भगवत्याः श्रुतेः आदेशं मनसि निधाय कश्चित् अनूह्यसङ्कल्पः मया कृतः। एतेन ज्ञानसत्रव्याजेन ममापि अत्र स्वाध्यायो भवति, स्वाध्यायनिरतेन मया केचन वत्सहाध्यायिनः अपि अस्मिन् कर्मणि नियोजनीयाः, ये जिज्ञासवः साधवः आरादपि ज्ञानमिच्छन्ति तेषां सर्वेषामपि भवतु अत्र उपयोगः इति धिया मया अधुना अत्र एतत् कार्यं स्वीकृतम्। आचार्यः पूर्वरूपम् अन्ते वास्युत्तररूपम् इति आचार्यान्तेवासिनोः सह यत्नेनैव फलति ज्ञानम्। तस्मात् एतस्मिन् ज्ञानसत्रे भागं गृह्णतां भवतां सर्वेषामपि स्वागतम्। सुदर्शनमहोदयस्य महता प्रयासेन महत्या सङ्ख्यया भवन्तः सर्वे सम्प्राप्ताः। वस्तुतस्तु उपनिषत्सु उपनिषण्णः गुरोस्सविधे उपसमीपे निषण्णः छात्रः विद्यामधिगच्छति। अधुना उपेत्यस्य अर्थः परिवर्तितः। उप इति अन्तर्जालद्वारा सामीप्यं प्राप्य इत्यर्थः, एवञ्च अन्तर्जालद्वारा वयं सर्वे समीपवर्तिनः, दूरवर्ति तद्दूरे तद्वन्तिके विषये श्रूयते, तद्दूरे तद्वन्तिके वयं दूरेपि स्मः समीपेपि स्मः। एवं ज्ञानजिज्ञासया अथवा जिज्ञासया समीपं गताः सर्वे वयं ज्ञानसत्रे अस्मिन् भागं गृह्णीमः इति पुनरेकवारं भवतां स्वागतं व्याहरन् अहं विषयं प्रवेष्टुमिच्छामि। यद्यपि शास्त्रस्वाध्यायदृष्ट्या मया पातञ्जलदर्शनं स्वीकृतम्, पातञ्जलदर्शनं योगदर्शनेषु अन्यतमं। योगदर्शनानि नाना भवन्ति, पातञ्जलदर्शनमपि तत्र अन्यतमम्। महोदय मां होस्ट् कुर्वन्तु, अहं म्यूट् कार्यं स्वीकरोमि। तदेव महोदय वृत्तिर् सम्यक् न दृश्यते। किं न दृश्यते? शेर् स्क्रीन् द्वारा सम्यक् न दृश्यते टेक्स्ट्। हा तत् तत् करोमि, तद् इतोपि नारब्धं मया। अस्तु करिष्यामि। अस्तु मम इदानीम् एतत् कार्यं गतं खलु, म्यूट् इत्यादि कार्यं गतं। अधुना योगदर्शनस्य पातञ्जलयोगदर्शनस्य व्याख्यानं करिष्यामि। श्रीभोजदेवकृतवृत्तिसमाश्रयेण भोजदेवेन एका वृत्तिः संरचिता, यां वृत्तिं समाश्रित्य अहमधुना पातञ्जलयोगदर्शनस्य व्याख्यानं करोष्यामि। एतत्तु एतज्ज्ञानसत्रं गैर्वाण्यवाण्या भवति, गैर्वाणवाण्या एव व्याख्यानमहं करिष्यामि। सरलया भाषया एव विवरीतुं कञ्चित् प्रयासं करिष्यामि। यदि कस्यचित्
सः कक्षानन्तरं मम सम्पर्कं कुर्यात्, तत्र कीदृशः क्लेशः इति विज्ञाय आदिमकक्षासु अग्रिमकक्षासु अहं तस्य क्लेशस्य परिहारं कर्तुं प्रयते. वस्तुतस्तु कदाचित् मम भाषा गभीरा स्यात्, वेगवती स्यात्, यथाशक्ति अहं पदशः विभज्य सन्धिमकृत्वा दीर्घवाक्यानि अकृत्वा व्याख्यानं कर्तुं प्रयासं करिष्ये. तथापि यतः तत्र महत्या संख्यया जनाः अत्र प्रविष्टाः जिज्ञासवः, तेषां सर्वेषां सौकर्यं स्यात्, सौलभ्यं स्यात्, विषयज्ञानं स्यात् इति धिया सरलां भाषामाश्रित्य, सरलपद्धतिमाश्रित्य मन्दं मन्दं वाक्यानि उच्चार्य अहं व्याख्यानं करिष्यामि. विषयगाम्भीर्यानुरोधेन कदाचित् शास्त्रीयां पद्धतिमाश्रित्य अहं व्याख्यानं करिष्यामि. तत्र यदि कस्यचित् क्लेशः तर्हि अहं बोधनीयः. अधुना मया मुखपुटे अस्य यन्त्रस्य पुटे यत् दर्शितं तत्र भोजवृत्तिः भवतां सर्वेषां दृष्टिपथम् आगच्छति. भोजवृत्तिः पातञ्जलयोगसूत्रं धारेश्वरभोजदेवविरचितराजमार्तण्डवृत्तिसंहितम्. एवञ्च एषा वृत्तिः राजमार्तण्डवृत्तिः इति उच्यते. यद्यपि भोजदेवेन विरचितम् इदं व्याख्यानम्, एतस्य व्याख्यानस्य राजमार्तण्डवृत्तिः इति नाम. अहमधुना ग्रन्थारम्भं करिष्यामि. ग्रन्थादौ विघ्ननिवारणार्थं गुरुदेवतानमस्कारः करणीयः, मङ्गलम् आचरणीयं, तदनुसारेण आपादमूलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत्, तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः इति गुरुस्मरणं करोमि. भवन्तः अपि स्वस्वगुरुदेवताः नमस्क्रियन्ताम्. वृत्तिकारः ग्रन्थादौ मङ्गलमाचरति. देहाश्रेयांसि तनूतुवः, दुष्प्रापमपि यत् स्मृत्या जनः कैवल्यमश्नुते इति मङ्गलाचरणपद्यम्. देहार्थयोगः, शिवयोः देहार्थयोगः, शिवश्च शिवा च शिवौ, शिवा च शिवश्च शिवौ. शिवा शिवस्य अर्धाङ्गिनी सति. शिवा च शिवश्च, शिवश्च शिवा च इत्युभयथापि शिवौ, शिवयोः दम्पत्योः, शिवसत्यो सतीशिवयोः दम्पत्योः देहार्थयोगस्सञ्जातः. यतः एकस्मिन्नेव देहे द्वौपि दम्पती प्रविष्टौ, तत्र अर्धनारीश्वररूपेण स्वयं भगवान् शिवः स्थितः. तत्र यस्मिन् शरीरे शिवश्च अर्धशरीरं गृह्णाति, शिवा च सती अर्धं शरीरं गृह्णाति, तस्मात् तयोः देहार्थयोः योगः सञ्जातः. यत्र ययोः देहार्थयोः योगस्सञ्जातः तादृशः योगः, स योगः वः युष्माकं सर्वेषां शय्यांसि तनोतु, मङ्गलानि करोतु इति प्रार्थना. यतः इदं योगसूत्रव्याख्यानं, योगसूत्रव्याख्याने विषयः योगः, फलरूपेण योगः, साधनरूपेणापि योगः अत्र प्रस्तूयते.
यद्यपि शिवयोः आदिदम्पत्योः शिवयोः देहार्थयोगः यः सञ्जातः स च योगः अस्माभिः प्राप्तव्यः. तदेव खलु कैवल्यमित्युच्यते. केवलत्वं नाम तत्र भेदं परित्यज्य, भेदं सर्वं परित्यज्य एकीभवनं, परेवये सर्वे एकीभवन्ति इति एकीभवनं यत् फलम्, ऐक्यं यत् फलं, तत् फलं शिवयोः प्राप्तमस्ति देहार्थयोगेन. तद्दृश्यते. तस्मात् देहार्थयोगः शिवयोः सः वः श्रेयांसि मङ्गलानि तनोतु इति प्रथमं प्रार्थना क्रियते. दुष्प्रापमपि यत्स्मृत्य जनः कैवल्यम् अश्नुते. यत् यत्स्मृत्य, यस्य योगस्य स्मृत्य, स्मरणेन यत्स्मृत्य, यत्स्मृत्य इत्यस्य व्याख्यानं यत्स्मृत्य यस्य योगस्य शिवार्थस्मृत्या स्मरणेन जनः, यः भक्तजनः, सज्जनः, भक्तजनः, साधुजनः, साधकः, दुष्प्रापमपि अत्यन्तं प्राप्तुम् अशक्यमपि, केनापि प्राप्तुम् अशक्यमपि कैवल्यं, कैवल्यं नाम मोक्षः, ऐक्यम्, एकीभवनम् अश्नुते, प्राप्नोति. एवञ्च शिवयोः देहार्थयोगस्य स्मरणेन अस्माकमपि अत्यन्तं दुष्प्रापमपि कैवल्यं, मोक्षः प्राप्यते इति अर्थः. एवञ्च साधकः जनः यस्य देहार्थयोगस्य स्मृत्या स्मरणेन दुष्प्रापमपि दुःखेन कष्टेन प्राप्तुम् अशक्यमपि कैवल्यम् अश्नुते, सः तादृशः देहार्थयोगः. कयोः देहार्थयोगः? शिवयोः देहार्थयोगः. वः युष्माकं श्रेयांसि तनोतु इति व्याख्या. एतादृशं व्याख्यानं दण्डान्वयपद्धतिः इत्युच्यते. दण्डशः क्रमेण विशेषणानि स्वीकृत्य अन्वयं दर्शयित्वा क्रियापदे समन्वयं दर्शनं, एवं व्याख्या क्रियते. अन्यथापि अन्येन क्रमेण, आकाङ्क्षाक्रमेणापि वयं व्याख्यातुं शक्नुमः. कथं? तनोतु इति प्रथमं क्रियापदं स्वीकर्तव्यं. तनोतु, करोतु इत्यर्थः, विस्तारयतु इत्यर्थः, करोतु इत्यर्थः. प्रश्नः कः करोतु? कः इति क्रिया, क्रियायां कर्तराकाङ्क्षा भवति. सः करोतु. सः कः? सः देहार्थयोगः. देहार्थयोगः इत्युक्ते देहार्थयोगः चेत् कस्य देहार्थयोगः? कयोः देहार्थयोगः? शिवयोः देहार्थयोगः. ब्रेक् आवश्यकं. किं तनोतु? श्रेयांसि तनोतु. केषां श्रेयांसि तनोतु? वः श्रेयांसि तनोतु. तर्हि देहार्थयोगस्य विशेषणमत्र क्रियते. यस्य स्मृत्या, यत्स्मृत्या देहार्थयोगस्मृत्या अश्नुते, प्राप्नोति. कः प्राप्नोति? जनः प्राप्नोति. किं प्राप्नोति? कैवल्यं प्राप्नोति. कीदृशं कैवल्यं प्राप्नोति? दुष्प्रापमपि कैवल्यं प्राप्नोति. एवं क्रियापदमुखेन कारकाणि संयोज्य क्रियापदं स्वीकृत्य क्रियायां यानि कारकाणि अन्वितानि भवन्ति आकाङ्क्षया तानि कारकाणि मनसि कृत्य एवम् अन्वयप्रदर्शनमपि एकः क्रमः. स च क्रमः आकाङ्क्षाक्रमः इत्युच्यते. आकाङ्क्षाक्रमेण व्याख्यानम् इत्युच्यते. उभयथापि मया व्याख्यानं दर्शितम्. एक ब्रेक् आवश्यकं महोदय. प्राचीन व्याख्यापद्धतिरपि अस्माभिः अवगन्तव्यः. तद्दृष्ट्या इदम् एवं व्याख्यातं मया. महोदय क्षम्यताम्, एकं ब्रेक् आवश्यकम्. महोदय. ज्ञातं ज्ञातं. प्रथमदिनम् इत्यतः वयं किञ्चित् पूर्वमेव प्रारम्भं कृतवन्तः, अतः एतद् एण्ड् कृत्वा पुनः सर्वैः प्रवेशनं करणीयं भवति. ओहो, जनाः अत्र नागताः वा? आगतास्सन्ति, किन्तु वयं केवलं 40 निमेषेभ्यः सत्रं स्वीकृतवन्तः किल. अस्माभिः प्रथमदिनम् इत्यतः 15 निमेषेभ्यः पूर्वमेव प्रारम्भः कृतः.
चत्वारिंशत् निमेषः इदानीं समाप्यते, अतः यदि वयं स्थगनं कृत्वा पुनः आरम्भं कुर्मः पुनः चत्वारिंशत् निमेषाः लभन्ते इति. हा एवम् एवं, तर्हि इदानीं प्रथमव्याख्यानेन इदं स्थापयामि, पुनः करणीयमिति वा? अस्तु, इदानीं अनौन्स्मेण्ट् फार् आल् आफ़् यू, द मीटिङ्ग् विल् एण्ड्, प्लीस् अगेन् रीजाय्न् द मीटिङ्ग् with the same link. You don't have to wait for a link. Okay, I will end the meeting. Please start the click on the link again and rejoin the meeting. Siddham. చెప్పండి. పునః సిద్ధం మహోదయ, అన్మ్యూట్ క్రియతాం భవంతః, కేవలం భవంతః. త్రివిధాన్యపి దుఃఖాని యదనుస్మరణం నృణాం, యదనుస్మరణాత్ నృణాం ప్రయాంతి సద్యో విలయం తంస్తు శివమవ్యయం. ద్వితీయ పద్యేన స్వాభీష్టం దైవం శివం స్తౌతి. స్తుమః స్తుమః ఇతి స్తోత్రం కుర్మః ఇత్యర్థః. స్తున్ స్తుతౌ ఇతి ధాతోః బహువచనే రూపం. స్తుమః స్తౌమి స్తువః స్తుమః ఇతి బహువచనే రూపం. స్తుమః కం స్తుమః తం స్తుమః కః సః సహ శివః శివం. ఏవం చ స్తుమః శివం స్తుమః తం శివం స్తుమః. కీదృశోయం శివః అవ్యయం. అవ్యయమితి నాశరహితం ఇత్యర్థః. కీదృశం శివం శృణుమః? నాశరహితం, అవ్యయం, నాశరహితం శివం స్తుమః. తస్య విశేషణం యదనుస్మరణాత్, యస్య శివస్య అనుస్మరణాత్, యస్య శివస్య నిరంతరస్మరణాత్ నృణాం మనుష్యాణాం, నృణాం మనుష్యాణాం. నృహింసాయామితి ధాతోః నరాః, నరాః భవంతి నశ్యమానాః. యతః నరః నశ్యతి, శరీరధారీ నరః నశ్యతి, తస్మాత్ నృణాం వినశ్యమానానాం, వినశ్యదవస్థాపన్నానాం మనుష్యాణాం. త్రివిధాని ఆదిభౌతికం, ఆధ్యాత్మికం, ఆదిదైవికం చేతి త్రివిధం దుఃఖం సర్వేషాం భవతి. తాని త్రివిధాన్యపి దుఃఖాని సద్యః శివస్య అనుస్మరణాత్ అనంతరం, అనుక్షణమేవ తత్క్షణమేవ సద్యః కాలవ్యత్యయమంతర విలయం నాశం యాంతి ప్రయాంతి. దుఃఖాని విలయం నాశం యాంతి. యస్య శివస్య స్మరణమాత్రేణ సర్వాణి దుఃఖాని నశ్యంతి ఇత్యర్థః. అస్మాకం సర్వాణి దుఃఖాని నశ్యంతి. తాదృశం అవ్యయం నాశరహితం, యతః నరాః నాశ వినాశినః, తే స్వస్య అవినాశిత్వం ప్రాప్తుం అవ్యయరూపం యః అవినాశీ భవతి తాదృశం శివం ప్రార్థయంతే. ఇదానీం కహ కం ప్రార్థయతే? నిర్ధనః ధనికం ప్రార్థయతే, అవిద్యావాన్ విద్యావంతం ప్రార్థయతే. ఏవం భగవాన్ శివః అవ్యయః నాశరహితః, తం వయం నాశసహితాః ఏ వినాశినః సాధకాః తే అవినాశిత్వం ప్రాప్తుం శివం అవ్యయం ప్రార్థయంతే. ఇత్ర పాతంజలయోగస్య అనుష్ఠానేన కిం ప్రాప్యతే? అవినాశిత్వం ప్రాప్యతే, అవ్యయత్వం ప్రాప్యతే. తదేవ దర్శయితుం అత్ర శివం అవ్యయమితి, అవ్యయరూపం శివం అత్ర దైవం మంగళపద్యే స్మరతి స్మృతికారః. త్రివిధాన్యపి దుఃఖాని యదనుస్మరణాత్ నృణాం ప్రయాంతి సద్యో విలయం తం స్తుమశ్శివమవ్యయం. మ్యూట్ ఆల్ కరిష్యామి పునః.
तृतीयं पद्यं पतञ्जलि मुनेरुक्तिः काप्य पूर्वाजयत्यसो पुं प्रकृत्योः वियोगोऽपि योगयित्तितो यया. इदम् अपूर्वं पद्यम्, अत्यन्तं रमणीयं पद्यम्, अत्यन्तं मदिष्टं पद्यम् एषु पद्येषु, एतेषु पद्येषु. पश्यत, पतञ्जलिमुनेः उक्तिः, पतञ्जलिः भाष्यं रचितवान्, सूत्राणि रचितवान्. एतानि सूत्राणि पतञ्जलिमुनेः उक्तिरूपाणि. पतञ्जलिमुनेः उक्तिः कापि अपूर्वा, कदापि इतरैः कदापि पुनः म्यूट् क्रियते. इतरैः कैरपि इतरैः अदृष्टपूर्वा, इतरैः असृष्टपूर्वा, विरक्षणा इति अस्मिन् अर्थे काप्यपूर्वा असौ पतञ्जलिमुनेः उक्तिः सूत्ररूपा उक्तिः जयति. उत्कृष्टो वर्तते, उत्कृष्टा वर्तते इत्यर्थः. अत्यन्तम् उजयति इत्युक्ते उत्कृष्टा वर्तते. किमर्थं विलक्षणा एषा अपूर्वा इति वैलक्षण्यं द्योतयति. अस्याः उक्तेः एतेषां सूत्राणाम् एतस्य ग्रन्थस्य वैलक्षण्यं किमिति किमित्युक्ते, एषः यद्यपि योगग्रन्थः, अस्य फलं किं भवति इत्युक्ते वियोगः, वस्तुयोगः. योगः एव अत्र प्राप्यः, परन्तु पुंप्रकृत्योः वियोगः अनेन जायते. यदा योगः क्रियते, योगेन द्वारा यदा योगः प्राप्तः, योगः फलरूपेण प्राप्तः, कैवल्यरूपः योगः यदा प्राप्तः, तदानीं तत्फलरूपेण, आनुषङ्गिकफलरूपेण पुंप्रकृत्योः, पुरुषप्रकृत्योः वियोगः जायते. वियोगः अपि तत्र जायते. प्रकृतिर्नाम बन्धरूपिणी प्रकृतिः. पुरुषः साधकः चेतनः, एवञ्च चेतनस्य प्रकृतेश्च वियोगः जायते यदा योगः प्राप्यते. एवञ्च पुंप्रकृत्योः वियोगः अपि योगः इति अनेन प्रतिपाद्यते, अनेन ग्रन्थेन प्रतिपाद्यते. तस्मात् एतादृशः ग्रन्थः, पतञ्जलिमुनेः उक्तिरूपः ग्रन्थः अत्यन्तं विलक्षणः, सर्वोत्कृष्टः वर्तते इति आलङ्कारिकभाषया वर्णयति पतञ्जलिमुनेः भाष्यं, पतञ्जलिमुनेः सूत्राणि. पतञ्जलिमुनेरुक्तिः काप्यपूर्वाजयत्यसौ पुं प्रकृत्योः वियोगोऽपि योगः इत्युदितो यय. तत्र विरोधाभासः दृश्यते. योगः अपि योगः इत्युदितः इति विरोधाभासालङ्कारः अत्र वर्तते. तदनु अग्रिमं पद्यं जयन्ति वाचः फणिभर्तुः आन्तरस्फुरत्तमस्तोमनिशाकरत्विषः. उच्चारणे क्लेशः अनुभूयेत. भवन्तः एकेपि प्रयत्नं कर्तुम् इच्छन्ति, प्रयत्नः क्रियतां. जयन्ति वाचः फणिभर्तुः आन्तरस्फुरत्तमस्तोमनिशाकरत्विषः. पुनः एकवारं कथयामि. जयन्ति आन्तरस्फुरत्तमस्तोमनिशाकरत्विषः. विभाव्यमानाः सततं मनांसि याः सतां सदानन्दमयानि कुर्वते. फणिभर्तुः वाचः जयन्ति. पुनरेकवारं योगसूत्रग्रन्थमेव स्तौति. फणिभर्तुः, फणी नाम सर्पः. यद्यपि पतञ्जलिः सर्पाकारेण वर्तते, शेषावतारः इति प्रथा, तदर्थं फणिभर्तुः पतञ्जलिमुनेः, शेषावतारस्य पतञ्जलिमुनेः वाचः याः उक्तयः जयन्ति, उत्कृष्टाः वर्तन्ते.
जयन्ति इत्युक्ते कस्यचित् युद्धे जयः इति अर्थः, श्रीराम जयः, जय जय श्रीराम इत्युक्ते तस्य अर्थः, जय इत्युक्ते अन्यस्य उपरि जयः प्राप्तव्यः इति अर्थः, अत्र अर्थः उत्कृष्टः वर्तते इत्यर्थः, उत्कर्षद्योतकः जयशब्दः, जयः नाम जयति नाम उत्कर्षते उत्कृष्टो वर्तते इत्यर्थः। कीदृशाः वाचः, तत्र विशेषणम् आन्तरस्फुरत्तमस्तोमनिशाकरत्विषः, तत्र निशाकरः चन्द्रः, चन्द्रस्य त्विषः कान्तयः, यथा चन्द्रस्य चन्द्रिकाः भवन्ति किरणाः भवन्ति, निशाकरत्विषः चन्द्रस्य कान्तयः, चन्द्रस्य किरणाः चन्द्रिकाः, किं कुर्वन्ति चन्द्रिकाः, आन्तरस्फुरतमस्तोम निशाकरत्विषः, आन्तरे हृदये तमः, यत् तमः वर्तते अन्तर अत्यन्तं निबिडम् अन्धकारं यद्वर्तते अज्ञानरूपम् अन्धकारं, तस्य तमसः स्तोमः समूहः, तस्य समूहस्य निशाकरत्विषः चन्द्रिकाः इव, यथा चन्द्रिकाः यदा प्रविशन्ति तदानीं यथा रात्रौ निबिडम् अन्धकारमपि दूरं गच्छति तथा हृदये अज्ञानरूपं यत् तमः तत् दूरे गच्छति, एवञ्च तत्र किं कारणं, पतञ्जलिमुनेः चन्द्रिकारूपाः पतञ्जलिमुनेः उक्तयः आन्तरं प्राप्य अस्माकं मनः सम्प्राप्य मनसि विद्यमानम् अन्धकाररूपम् अज्ञानं दूरे कुर्वन्ति इत्यर्थः। तादृशाः चन्द्रिकासदृशाः वाचः जयन्ति, कथं केवलम् एकवारं श्रवणमात्रेण सूत्राणां पठनमात्रेण किम् अस्माकं मनसि विद्यमानः सर्वोऽपि अन्धकारः दूरं गच्छति इति पृष्टे स कथयति, याः उक्तयः वाचः सतां सज्जनानां साधकानां मनांसि सदानन्दमयानि कुर्वन्ति, सदा आनन्दमयानि यथा भवन्ति तथा कुर्वन्ति, कदा सततं विभाव्यमानाः, यदा च ताः वाचः सततं विभाव्यमानाः सततं चिन्त्यमानाः मनसि, ताः उक्तयः संस्थाप्य सर्वदा चिन्त्यमानाः ताः उक्तयः अस्माकं सज्जनानां साधकानां मनांसि चेतांसि सदानन्दमयानि कुर्वते, यथा सदा आनन्दपूर्णानि भवन्ति तथा ते ताः कुर्वन्ति इत्यर्थः। एवञ्च केवलं विभाव्यमानाः सततं विभाव्यमानाः इति विशेषणेन किं द्योतितं, केवलं वाचां श्रवणमात्रेण अस्माकं मनसि विद्यमानं तमः अज्ञानं दूरं गच्छति इति नास्ति, तत्र आनन्दः प्राप्यते इति नास्ति, अपि तु विभाव्यमानाः इति विशेषणेन द्योत्यते यत् मननेन तासां वाचां निरन्तरं मननेन अनुसन्धानेन एव मनसि विद्यमानं तमः दूरं गच्छति, मनांसि सर्वाण्यपि आनन्दमयानि आनन्दपूर्वाणि आनन्दपूर्णानि भवन्ति इति अर्थः। जयन्ति वाचः फणिभर्तुः आन्तरस्फुरत्तमस्तोमनिशाकरत्विषः, विभाव्यमानाः सततं मनांसि याः सतां सदानन्दमयानि कुर्वते। महाशय, भर्तुः एतत् किमर्थम् उक्तम्? फणि इति सर्पः, सर्पाणां भर्ता भवति शेषः, फणिनां भर्ता फणिभर्ता
फणिवर्ता शेषः शेषस्य वाचः इत्यर्थः शेषावतार तत्र स्फुरत् शब्दः कुत्र अन्वेतव्यः इति मम इदानीमेव मनसि जिज्ञासा जाता व्याख्याकाले आन्तरस्फुरत्तमः तमसि वर्णयितुं शक् तमसि स्फुरत् शब्दः न युक्तः यतः तमः न स्फुरति खलु स्फुरणं नाम प्रकाशनम् आन्तरे हृदये तमः कथं स्फुरति तमस्तु स्फुरणं नाशयति आन्तरस्फुरत्तमस्तोम निशाकरत्विषः इति कथमन्वयः इति मम मनसि एव कश्चन सन्देहः जातः एवं व्याख्यानं कर्तुं शक्यं मम प्रश्नः अवगतः वा सर्वैः आन्तरस्फुरत्तमः इति वक्तुं न शक्यते अन्तरे मनसि स्फुरत् तमः इति वक्तुं नैव शक्यते तमस्तु न स्फुरति तर्हि एवम् अन्वयः कर्तव्यः तमसां स्तोमः तमस्तोमः तमस्तोमस्य निशाकरत्विषः तमस्तोमनिशाकरत्विषः आन्तरे स्फुरन्तः तमस्तमस् निशाकरत्विषः त्रिट् त्विषौ त्विषः इति बहुवचनम् आन्तरे स्फुरन्त्यः तमस्तोमनिशाकरत्विषः एवञ्च चन्द्रस्य निशाकरस्य याः त्विषः कान्तयः ताः आन्तरे स्फुरन्त्यः अस्माकं मनसि स्फुरन्ति तद्वारा तमसः निवारणं भवति इति स्फुरत् शब्दस्य अन्वयः निशाकरत्विट् इत्यत्र त्विट् शब्दे शब्दार्थे अन्वयः न तु तमसि अन्वयः कर्तव्यः आन्तरस्फुरत्तमस्तोमनिशाकरत्विषः अस्तु कुर्वते इति बहुवचनं कुरुते कुर्वाते कुर्वते कुर्वते इति बहुवचनं याः कुर्वते एकवचनमिति न भ्रान्तव्यम् एतत्तु कदाचित् आरम्भिकाः अपि अत्र अनेके छात्रास्सन्ति इत्यतः मया एते विषयाः केचन अत्र उक्ताः अधुना शब्दानामनुशासनं विदधता पातञ्जले कुर्वता वृत्तिं राजमृगाङ्कसंज्ञकमपि व्यातन्वता वैद्यके वाक्चेतोपुषां मलः फणिभृतां भर्त्रेव येनोद्धृतः तस्य श्रीरणरङ्गमल्लनृपतेः वाचो जयन्त्युज्ज्वलाः अत्यन्तं संक्षेपेण एतस्य पद्यस्य अर्थं वर्णयिष्यामि यद्यपि श्रीरणरङ्गमल्लनृपतेः उज्ज्वलाः वाचः जयन्ति इति व्याख्या इति तस्य नाम श्रीरणरङ्गमल्लनृपतेः व्याख्याकर्तुः एव याः वाचः ताः जयन्ति ताः अपि उत्कृष्टाः वर्तन्ते इति वर्णनं व्याख्यानमपि उत्कृष्टमिति तत्र अस्य व्याख्याकर्तुः व्याख्यानस्यापि किञ्चित् अस्ति वैशिष्ट्यं सः यथा पतञ्जलिः ग्रन्थत्रयं रचितवान् एकं पाणिनीये व्याकरणे पाणिनीयदर्शने तस्य महाभाष्यं तदनन्तरं वैद्यकमपि तेन रचितम् आयुर्वेदः अपि पतञ्जलिना रचितः तदनन्तरं तेन योगसूत्राणि रचितानि एवं एतद्द्वारा यथा पतञ्जलमुनिः वाक् चेतो उपुषां मलानि दूरे कृतवान् निराचकार तथा अयं व्याख्याता अपि त्रिषु ग्रन्थेष्वपि स्वस्य व्याख्यानं वृत्तिं रचितवान् अस्ति शब्दानाम् अनुशासनं विदधत येन फणिभृतां भर्त्रा इव फणिभृतां भर्त्रा पतञ्जलिना यथा वाक्चेतो उपुषां मलः निराकृतः उद्धृतः तथैव एतेन व्याख्याकर्त्रापि किं किं कृतम् इत्युक्ते शब्दानुशासनमपि लिखितं शब्दानुशासनग्रन्थः कश्चित् लिखितः
तदनन्तरं पातञ्जले कुर्वता वृत्तिं, पातञ्जले नाम योगसूत्रे, योगसूत्रविषये इयं वृत्तिः तेन रचिता, एतादृशी वृत्तिः इदानीं या वृत्तिः अत्र पठ्यते सा वृत्तिः तेन व्याख्यात्रा रचिता। पश्यतु अत्र पातञ्जले इति सप्तमविभक्तिरस्ति, पातञ्जले सूत्रे वृत्तिः रचिता, पातञ्जलविषये इत्यर्थः, पातञ्जलसूत्रविषये वृत्तिः व्याख्यानं कुर्वता, तृतीयविभक्तिः कुर्वता। वैद्यके ಆಯುರ್ವೇದಗ್ರಂಥೆ ಆಯುರ್ವೇದ ವಿಷಯ ರಾಜಮೃಗಾಂಕ ಸಮ್ಯಕಂ, ರಾಜಮೃಗಾಂಕಃ ಇತಿ ನಾಮನಾ ಏಕಂ ವ್ಯಾಖ್ಯಾನಮಪಿ ರಚಿತಂ ತೇನ ವ್ಯಾತನ್ವತ ಏವಂ ಶಬ್ದಾನಾಂ ಅನುಶಾಸನಂ ವಿಧತ್ತ ಪಾತಂಜಲೇ ವೃತ್ತಿಂ ಕುರ್ವತ ವೈದ್ಯಕೆ ರಾಜಮೃಗಾಂಕ ಸಮ್ಯಕಮಪಿ ವ್ಯಾತನ್ವತ ಏನ ವ್ಯಾಖ್ಯಾಕರ್ತ್ರ ಫಣಿಭೃತಾಂ ಭರ್ತ್ರಾ ಭರ್ತಾ ಪತಂಜಲಿ ತೇನ ಇವ ಯಥಾ ತೇನ ಕೃತಂ ತಥಾ ಕಿಂ ಕೃತಮನೇನ ವಾಕ್ ಚೇತೋ ವಪುಷಾಂ ಮಲಃ ಉದ್ಧೃತಃ ವಾಕ್ ವಾಣಿ ಚೇತಃ ಮನಃ ವಪುಃ ಶರೀರಂ ಏವಂಚ ಶಬ್ದಾನುಶಾಸನೇನ ವಾಕ್ ಮಲಃ ದೂರೇಕೃತಃ ವಾಚಾಂ ಮಲಃ ಉದ್ಧೃತಃ ಪಾತಂಜಲೇ ವೃತ್ತಿಂ ಕುರ್ವತಾ ಪಾತಂಜಲ ಸೂತ್ರ ವಿಷಯ ವ್ಯಾಖ್ಯಾನಕರಣೇನ ಚೇತೋ ಮಲಃ ಚೇತಸಃ ಮನಸಃ ಮಲಃ ಅಜ್ಞಾನಂ ಉದ್ಧೃತಃ ದೂರೇ ಸ್ಥಾಪಿತಃ ಏವಂ ವಪುಷಿ ಶರೀರೇ ವೈದ್ಯಕೇ ರಾಜಮೃಗಾಂಕ ಸಮ್ಯಕಂ ವ್ಯಾಖ್ಯಾನಂ ವಿರಚಯ್ಯ ವಪುಷಿ ಶರೀರೇ ಯಃ ಮಲಃ ಸ ಚ ಮಲಃ ದೂರೇಕೃತಃ ಏವಂ ಪತಂಜಲಮುನಿನಾ ಯತ್ಸರ್ವಂ ಕೃತಂ ತಥಾ ತಸ್ಯ ವ್ಯಾಖ್ಯಾ ತಸ್ಯ ಗ್ರಂಥೇಷು ವ್ಯಾಖ್ಯಾನಂ ಕುರ್ವತಾ ವೃತ್ತಿಕಾರೇಣಾಪಿ ತತ್ಸರ್ವಂ ಫಲಂ ಆಸಾದಿತಂ ತಸ್ಯ ತಾದೃಶಸ್ಯ ಶ್ರೀರಣರಂಗಮಲ್ಲ ನೃಪತೇ ವಾಚಃ ಭೋಜರಾಜಸ್ಯ ವಾಚಃ ಉಜ್ವಲಾಃ ಅತ್ಯಂತಂ ಪ್ರಕಾಶಮಾನಾಃ ಜಯಂತಿ ಉತ್ಕೃಷ್ಟಾಃ ವಿದ್ಯಂತೆ ಇತಿ ಸ್ವವ್ಯಾಖ್ಯಾ ವಿಷಯೇಪಿ ವೈಶಿಷ್ಟ್ಯಂ ವರ್ಣಯತಿ ಗ್ರಂಥಕಾರಃ ಶಬ್ದಾನಾಂ ಅನುಶಾಸನಂ ವಿದಧತ ಪಾತಂಜಲೇ ಕುರ್ವತ ವೃತ್ತಿಂ ರಾಜಮೃಗಾಂಕ ಸಂಯಂಗಮಪಿ ವ್ಯಾತನ್ವತ ವೈದ್ಯಕೆ ವಾಕ್ಚೇತೋ ವಪುಷಾಂ ಮಲಃ ಪ್ರಣಿಭೃತಾಂ ಭರ್ತ್ರೇವ ಯುವನೋದ್ಧೃತಃ ತಸ್ಯ ಶ್ರೀರಣರಂಗಮಲ್ಲ ನೃಪತೇಃ ವಾಚೋ ಜಯಂತು ಜ್ವಲಾಃ ಅತ್ರ ಅನ್ಯವ್ಯಾಖ್ಯಾನಾನಾಂ ಅನ್ಯಟೀಕಾಕಾರಾಣಾಂ ನಿಂದಾಂ ಕಿಂಚಿತ್ ಕರೋತಿ ಯದ್ಯಪಿ ವ್ಯಾಖ್ಯಾಕಾರಾಃ ಬಹವಃ ಬಹ್ವ್ಯಃ ವ್ಯಾಖ್ಯಾಃ ಉಪಲಭ್ಯಂತೆ ತಥಾಪಿ ಸರ್ವಾಸು ವ್ಯಾಖ್ಯಾಸು ಏತಾದೃಶಂ ವೈಶಿಷ್ಟ್ಯಂ ನ ಭವತಿ ಕಥಂ ವ್ಯಾಖ್ಯಾಃ ಭವಂತಿ ಇತ್ಯುಕ್ತೆ ಯದ್ ಅತೀವ ದುರ್ಬೋಧಂ ಇದಂತೂ ಅತ್ಯಂತಂ ಸುಂದರಂ ಪದ್ಯಂ ಕುತ್ರಾಪಿ ಅಸ್ಯ ಉಪಯೋಗಃ ಕರ್ತುಂ ಶಕ್ಯತೆ ದುರ್ಬೋಧಂ ಯದ್ ಅತೀವ ತದ್ವಿಜಹತಿ ಸ್ಪಷ್ಟಾರ್ಥವಿತ್ಯುಕ್ತಿಭಿಃ ಸ್ಪಷ್ಟಾರ್ಥೇಷ್ವತಿ ವಿಸ್ತೃತಿಂ ವಿದಧತಿ ವ್ಯರ್ಥೈಃ ಸಮಾಸಾದಿಕೈಃ ಅಸ್ಥಾನೇ ಅನುಪಯೋಗಿಭಿಶ್ಚ ಬಹುಭಿಃ ಜಲ್ಪೈಃ ಭ್ರಮಂತನ್ವತೆ ಶ್ರೋತೃಣಾಮಿತಿ ಶ್ರೋತೃಣಾಂ ಈ ಏಷ ತಕ್ತವ್ಯ ಶ್ರೋತೃಣಾಮಿತಿ ವಸ್ತು ವಿಪ್ಲವಕೃತಃ ಶ್ರೋತೃಣಾಮಿತಿ ವಸ್ತು ವಿಪ್ಲವಕೃತಃ ಸರ್ವೇಪಿ ಟೀಕಾಕೃತಃ ಸರ್ವೇಪಿ ಟೀಕಾಕೃತಃ ಟೀಕಾಕಾರಾಃ ಸರ್ವೇಪಿ ಕಿಂ ಕುರ್ವಂತಿ ಇತ್ಯುಕ್ತೆ ಯದ್ ಅತೀವ ಅವಗಂತುಂ ಶಕ್ಯಂ ನ ಭವತಿ ತಾದೃಶಂ ದುರ್ಬೋಧಂ ಯತ್ಕಿಮಪಿ ಭವತಿ ಚೇತ್ ತದ್ ವಿಜಹತಿ ತತ್ ತ್ಯಕ್ತ್ವಾ ಗಚ್ಛಂತಿ ಯತಃ ತೈರಪಿ ಸ ವಿಷಯಃ ನ ಜ್ಞಾತಃ ದುರ್ಬೋಧಂ ಸ್ವಯಮಪಿ ತ್ಯಕ್ತ್ವಾ ಗಚ್ಛಂತಿ ಯದ್ ಅತೀವ ದುರ್ಬೋಧಂ ತದ್ ವಿಜಹತಿ ತತ್ ತ್ಯಜಂತಿ ಇತ್ಯರ್ಥಃ ಅಸ್ತು ಸ್ಪಷ್ಟಾರ್ಥಂ ಯದ್ ಭವತಿ ತತ್ ಕಿಂ ಕುರ್ವಂತಿ ಯದ್ ದುರ್ಬೋಧಂ ಭವತಿ ತತ್ರ ತ್ಯಜಂತಿ ಇತಿ ನಾಸ್ತಿ ಕದಾಚಿತ್ ಕಿಂ ಕುರ್ವಂತಿ ಸ್ಪಷ್ಟಾರ್ಥಂ ಇತ್ಯುಕ್ತ ತ್ಯಜಂತಿ ಯದ್ಯಪಿ ತತ್ರ ವಯಮೇವ ಸೂತ್ರಸ್ಯ ಅರ್ಥಂ ಅವಗಂತುಂ ನೈವ ಶಕ್ನುಮಃ ಅತ್ಯಂತಂ ದುರ್ಬಲಾಃ ಮಂದಮತಯಃ ವಯಂ
यत्र अस्माकं सुबोधः न भवति तस्मिन् स्थले अत्यन्तं दुर्गमे दुर्बोधे स्थले त्यजन्ति इति तु निश्चितं, परन्तु त्यक्त्वा तावदेव न कुर्वन्ति, स्पष्टार्थम् इति लिखन्ति. एवञ्च तेषाम् अर्थः स्पष्टः स्यात्, अस्माकं तु शिष्याणाम् अर्थः स्पष्टो न जातः. स्पष्टार्थम् इति विलिख्य दुर्बोधं पदं त्यजन्ति. अग्रे किं कुर्वन्ति? स्पष्टार्थेष्वपि, वस्तुतः स्पष्टार्थः वयमेव यदि पश्यामः तर्हि विषयः अर्थः अत्यन्तं स्पष्टो भवति. तादृशेषु स्थलेषु, स्पष्टार्थेषु स्थलेषु, व्यर्थैः समासादिकैः अतिविस्तृतं विदधति, अत्यन्तं क्लिष्टं कुर्वन्ति. तत्र अत्यन्तं स्पष्टार्थे पदे व्यर्थैः समासभूयिष्ठैः वाक्यैः व्याख्यां विधाय अतिविस्तारं कृत्वा तत्र स्पष्टार्थे विषये तत्र यथा दुर्बोधः स्यात्, यथा बोध एव न स्यात्, तथा तत्र कुर्वन्ति व्याख्याकाराः. अथ केचन व्याख्याकाराः किं कुर्वन्ति? अस्थाने यत्र वस्तुतः अधिकव्याख्या नापेक्षिता तत्र बहुभिः जल्पैः अनुपयोगिभिश्च जल्पैः भ्रमं तन्वते. वस्तुतः तत्र किमपि नापेक्षितं, तथापि अनपेक्षिते स्थले अनुपयोगिभिः बहुभिः जल्पैः वाक्यैः भ्रमम् उत्पाद्य श्रोतॄन् त्यजन्ति. तेन श्रोतारः अत्यन्तं क्लिश्यन्ति. अस्थाने अनुपयोगिभिः बहुभिः जल्पैः भ्रमं तन्वते, एवं श्रोतॄणां भ्रमं तन्वते. एवं वस्तुविप्लवकृतः विद्यमानस्य अर्थस्य विप्लवम् उत्पादयन्ति, ततोपि भ्रमम् उत्पादयन्ति, कदाचित् सन्देहम् उत्पादयन्ति, कदाचित् दुर्बोधं जनयन्ति ग्रन्थं. तादृशः सर्वेपि टीकाकृतः व्याख्याकाराः उपलभ्यन्ते. तस्मात् अस्माभिः किं कृतं तत्सर्वं दृष्ट्वा? इतराः दृष्ट्वा, तासु व्याख्यासु एतान् दोषानपि दृष्ट्वा अहं किं करोमि इत्युक्ते उत्सृज्य विस्तरमुदस्य विकल्पजालं फल्गुप्रकाशमवधार्य च सम्यगर्थान् सन्तः पतञ्जलिमते विवृतिर्मयेयम् आतन्यते बुधजनप्रतिबोधहेतुः. स कथयति व्याख्याकारः तस्मात् विस्तरमुत्सृज्य, विस्तरः ग्रन्थविस्तरः, अल्पैः शब्दैः व्याख्याने सम्भवे बहुभिः शब्दैः यदा व्याख्या क्रियते तदा विस्तरः भवति. विस्तारः अर्थविस्तारः, विस्तरः शब्दविस्तरः. एवञ्च शब्दविस्तृतः शब्दानां बाहुल्ये ग्रन्थस्य विस्तरो जायते. अतः शब्दविस्तरं शब्दबाहुल्यम् उत्सृज्य त्यक्त्वा विकल्पजालमुदस्य, वृथा नानाविकल्पान् स्वीकृत्य, एषोऽप्यर्थः, एषः अपि अर्थः सम्भावितः, एषोऽप्यर्थः सम्भावितः, स च कोऽर्थः स्वीकार्यः, इत्येवं विकल्पान् परित्यज्य विकल्पजालम् उदस्य त्यक्त्वा फल्गुप्रकाशमवधार्य च सम्यगर्थान्. फल्गुप्रकाशं झटिति सुबोधः यथा जायते तदवधार्य, जनानां केन उपायेन प्रकाशः जायते, अल्पेन प्रयासेन प्रकाशः जायते इत्यवधार्य, सम्यगर्थान् अवधार्य मया किं क्रियते? पतञ्जलिमते, स्वमते नास्ति, स्वमतेन अयमर्थः इति नोच्यते, अपि तु पतञ्जलिमते मया इयं विवृतिः आतन्यते, व्याक्रियते, विवृतिः रच्यते इत्यर्थः. किमर्थम् इयं विवृतिः रच्यते इत्युक्ते बुधजनप्रतिबोधहेतुः. कीदृशी हेतुः व्याख्यानं, कीदृशं व्याख्यानं? बुधजनप्रतिबोधहेतुः. बुधाः ये जनाः पण्डिताः जानन्ति, ज्ञातव्यं जानन्ति, तादृशानां बुधजनानां प्रतिबोधः, इतोपि विशेषबोधः यथा स्यात् तथा तस्य बोधस्य हेतुभूता इयं विवृतिः व्याख्या मया आतन्यते इति स्वस्य व्याख्यानस्य
वैशिष्ट्यं निरूपयति ग्रन्थकारः स च व्याख्यानस्य आरम्भे प्रथमसूत्रम् उद्दिशति अथ समाधिपादः समाधिपादस्य अथ योगानुशासनम् अथ सर्वे उच्चरन्तु अथ योगानुशासनम् अथ योगानुशासनं महोदय समय नामशिष्यते इदानीं सर्वेषां नमस्कारः भवन्तः इदानीं वस्तुतः अत्र समयः दृश्यते सप्तनिमेषाः अवशिष्टाः दृश्यन्ते अतः अत्र सप्तनिमेषाः अवशिष्टाः दृश्यन्ते मम रिमेनिङ्ग् टैम् इति अतः भवन्तः अत्र एकेपि प्रष्टुमिच्छन्ति किञ्चित् अस्यैव विस्तारः क्रियते चेत् सम्यक् एवम् अत्र वस्तुतः मया आरम्भिकश्लोकेषु विस्तारः न कृतः अग्रे प्रतिपदं स्वीकृत्य व्याख्यां करिष्यामि यतः यन्मुख्यं तदेव वक्तव्यम् एते तु श्लोकाः भवद्भिः स्वयं ज्ञातुं शक्यन्ते एकेपि स्वस्य हस्तम् उत्तार्य प्रश्नम् इच्छन्ति कर्तुं शक्नुवन्ति प्लीज् रैज़ युवर् हेण्ड् टु आस्क् ए क्वश्चन् इफ् यु हेव् क्वश्चन् पुं प्रकृत्योऽपि वियोगः वियोग तत् विस्तरितुं शक्नोति वा महोदय तत्र यथा साङ्ख्ये मते उच्यते पुम् इति पुमान् पुरुषः प्रकृतिरिति बन्धिका माया एवञ्च या प्रकृतिः जडप्रकृतिर्वर्तते जडप्रकृतेः बन्धनेन चेतनः अत्र बद्धो वर्तते अभिमानेन पुरुषः अकर्तारं स्वं कर्तारमिति मन्यते प्रकृतैः प्रकृतेः गुणैः बद्धः जीवः चेतनः स्वस्मिन् कर्तृत्वं नास्ति स्वस्मिन् कर्तृत्वं नास्ति चेदपि प्रकृतेः बन्धवशात् सम्बन्धवशात् स्वस्मिन् कर्तृत्वम् आरोपयति अहमेव कर्ताहमिति मन्यते भगवद्गीतायाम् उच्यते खलु कर्ता अहमिति मन्यते तेनैव बन्धनं जायते तस्मात् यदा च प्रकृतिपुरुषविवेकः ज्ञातः प्रकृतिः भिन्ना वर्तते पुरुषः चेतनः चेतनश्च निष्कलङ्कः इति प्रकृतिपुरुषयोः विवेकः यदा स्पष्टो भवति तदानीं प्रकृतिः पुरुषं परित्यज्य गच्छति जडरूपिणी प्रकृतिः पुरुषं परित्यज्य गच्छति पुरुषस्तु तेन किं भवति पुरुषस्य कैवल्यं प्राप्तम् अत्र पश्यतः कैवल्यमेव योगः परन्तु यदा पुरुषप्रकृत्योः वियोगः न भवति यावत्पर्यन्तं तावत्पर्यन्तं योगः न प्राप्यते तस्मात् पुरुषप्रकृत्योः वियोग एव योगः तत्र वियोगः योगः इति तु शब्द वैरुध्यं दृश्यते खलु तेन अत्र अलङ्कारः सञ्जातः उक्तिवैचित्र्यं सञ्जातं तदुक्तिवैचित्र्यं मनसि निधाय अत्र आचार्यः अत्र वियोगः केन भवितुम् अर्हति तादृश नेक्स्ट् क्वेश्चन् इस् फ्रॉम शी हैज रेज्ड हर हैंड नमस्ते महोदय श्रोतृ ईणामिति अत्र अस्ति खलु अन्यत्र पाठभेदः अस्ति श्रोतॄणामिति कथं महोदय श्रोतॄणामि सम्यक् कथं मया परिवर्तनं कृतम् अत्र पश्यतु श्रोतॄणामिति मया परिवर्तनं कृतम् अस्तु महोदय धन्यवादः महोदय सदोषः अस्तु धन्यवादः महोदय हस्तम् उन्नयन्तु ये प्रश्नान् प्रष्टुम् इच्छन्ति हस्तमुन्नीतम् इदानीं उच्यतां हस्तमुन्नीत अत्र कर्तुं मनीषा मनीषा अन्म्यूट् अस्ति मनीषा उच्यताम्
फल्गु अस्ति नु अन्तिमे श्लोके एवम् एवं फल्गु पद फलस्य अर्थः कः इति वा फल्गुस्य अर्थः अर्थः फल्गु इति अल्पम् इत्यर्थः फल्गु इत्यल्पम् Using Hello? Zoom participant list, you can raise your hand to ask any question. Ha, uchitam. Esha kadachit prashna. Bhavati vadatu. Rohan Karmali has raised his hand. Atra kadachit raise his hand. Chitre kadachit video dwara uddharayati. Tat kadachit na... No, no, you have to raise your hand using... Mahashaya. Ha. Rohan vadatu. पञ्चमः श्लोकः योगेन चित्तस्य पदेन वाचा सदृशः अस्ति वा एवम् एवम् एवं तदेव तस्यैव श्लोकस्य व्याख्यानम् एतत् स्वस्मिन् तान् गुणान् आरोपयति व्याख्याकारः कः नाम न जानामि वीडियो द्वारा दृश्यते Two hands are raised. Neela Bhagini, you want to talk? You want to ask a question? Please go ahead. Chaturtha shloke nishakara tvishaha nama kim? Chaturtha shloke? Nishakara tvishaha. Nishakara tvishaha nama. कान्तयः त्रिशौ त्विषः त्रिषः नाम कान्तयः चन्द्रिकाः इत्यर्थः न न त्विषः अग्रे अस्ति न ज्ञातं भवति ट्विट् त्विषौ त्विषः इति शब्दः ट्विट् बहुवचनं ट्विट् इत्यस्य बहुवचनं तस्य अर्थः किं भवति चन्द्रिका प्रभाः इत्यर्थः चन्द्रिका प्रभाः प्रभाः निशाकरप्रभा आमां चन्द्रमसः प्रभा समाप्यते सत्रम् एकः प्रश्नः इदानीं समयः अतीतः तत्र टेक्निकल् एण्ड् भवति वाट्साप् मध्येपि प्रश्नाः इदानीं सन्ति केचित् प्रश्नाः सन्ति पुनः तत्र उत्तर्यते कृपया धन्यवादः नमस्कारः धन्यवादः